ॐ नमो भगवते रुद्राय। नमस्ते रुद्रमण्यवभूतो ददिशवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। या तदिशः शिवतमा शिवं बभूवते धनुः। शिवा शरव्यायातवतया नो रुद्रमुडया। या ते रुद्रशिवा तनोरघोरा पापकाशिनी। तया नस्तनुवासन्तमया गिरिसन्ताभिचाकसीः। यामिषं गिरिशन्तहस्ते बिभर्ष्यस्तवे। शिवाङ्गिरित्रतां कुरु माहि पुंसीः पुरुषं जगतो। शिवेन वचसा त्वा गिरिशाच्छा वदामसि। यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असतो। अध्यवोचतधिवक्ता प्रथमो देव्योऽभिषकु। अहेगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः। असौ यस्ताम्रो अरुणभुत बभ्रुः सुमङ्गलः। ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रसो वैशागुं हेडीमहे। असौ यो वसर्पति नीलग्रीवो विलोहितः। उतैनं गोपादृसन्नदृसन्नुदहार्यः। उतैनं विश्वा भूतानि सधृष्टो मृडयाचनः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे। अधो ये अस्य सत्त्वानोऽहं तेभ्यो करं नमः। प्रमुञ्च धन्वनस्त्वमुभयोरात्रियोज्याम्। याश्च ते अस्त इषभः पराता भगवो वपा। अवतत्यधनुस्त्वगुं सहस्राक्षसिते शुधे। निशीर्यशल्यानां मुखा शिवो नः सुमना भव। विद्यन्धनः कपर्दिनो विशल्यो बाणवागुम् उत। अनेषन्नस्येषव आभुरस्य निषङ्गतिः। या ते हेतिर्मेढुष्टम अस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा। नमस्ते अस्त्वायुधायानातताय धृष्णवे। उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो यदिषुधिस्तभारे अस्मन्निधेहितम्। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः।